सुप्रभातं भगिनी। ध्वनिः श्रूयते खलु? श्रूयते। आम्। ॐ वन्दे वाणी विनायकौ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। नमः सर्वेभ्यः। नमः सभायै। महता हर्षेण सूच्यते अद्य संस्कृतभारत्याः देहली प्रान्तेन लघुसिद्धान्तकौमुदीवर्गस्य चर्चासत्रम् आयोज्यते। अस्याः चर्चासत्रस्य ध्येयमन्त्रेण प्रारम्भः भविष्यति। अतः अहं ध्येयमन्त्रं वक्तुं विश्वनाथ महोदयाय निवेदयामि। विश्वनाथ महोदय। भवद्भ्यः सर्वेभ्यः नमो नमः। नमो नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। धन्यवादाः। इदानीं पठत संस्कृतं वदत संस्कृतम् इति गीतं गातुम् अहं दीपाली भगिन्यै निवेदयामि। दीपाली भगिनी। नमो नमः सर्वेभ्यः। संस्कृतगीतम्। पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि ज्ञानवैभवं वेदवाङ्मयं लसति यत्र भवभयापहारि मुनिविराजितम् कीर्तिराजिता यस्य प्रणयना व्यास भास कालिदास कार्तिकेय कविभिः स्थानमुर्जितं यस्य मन्वते वाग्विचिन्तिका हि वाक्षु यस्य वीक्षमधुरता यद्विना जना नैव जानते भारतीय संस्कृतिं सनातनाभिधाम्बरम्। पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे पुनरपि जयतु संस्कृतं संस्कृतिस्तथा संस्कृतस्य संस्कृतिश्च प्रणयनाच्च मनुकुलम्। जयतु संस्कृतं जयतु मनुकुलम्। जयतु जयतु संस्कृतं जयतु जयतु मनुकुलम्। पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि गृहे गृहे च पुनरपि गृहे गृहे च पुनरपि। भगिनी धन्यवादाः। पुनरेकवारं संस्कृतभारत्याः देहली प्रान्तेन आयोजितायां लघुसिद्धान्तकौमुद्याः चर्चासत्रे अस्मिन् भवतां समेषाम् अहं स्वागतं करोमि। अत्र अस्मिन् चर्चासत्रे केचन निर्देशाः सन्ति। भवन्तः सावधानतया
ध्यानेन शृण्वन्तु येषां निर्देशानाम् अस्माभिः पालनं करणीयम्। ये के अपि प्रश्नं पृच्छन्ति आदौ अनम्यूट् करणीयं, तदनन्तरं वीडियो ऑन करणीयं, तदनु प्रश्नः प्रष्टव्यः, अनन्तरं च म्यूट् करणीयम्। तदनन्तरं चर्चासत्रस्य किञ्चित् स्वरूपं वदामि। चर्चासत्रे 5 प्रश्नकर्तारः भविष्यन्ति, यतोहि सर्वेपि अध्येतारः 20 प्रश्नान् लिखित्वा प्रेषितवन्तः। तेषु केवलं 5 अध्येतॄणाम् एव चयनं जातम् अस्ति, यतोहि समयः सीमितः। अग्रे वयम् अन्येषाम् अपि अध्येतॄणां प्रश्नान् स्वीकरिष्यामः, अतः केवलं 5 अध्येतॄणाम् एव प्रश्नाः स्वीकरिष्यन्ते। तर्हि आदौ एकः अध्येता प्रश्नं पृच्छति, कदा पृच्छति, यदा तस्या वा नाम उच्चारणं भविष्यति। तदनन्तरं महोदया निर्देशं यच्छति यत् उत्तरं प्रदातुं सर्वे अपि समर्थाः, सर्वे अपि शक्नुवन्ति उत्तरं प्रदातुं, सर्वेषां कृते अवसरः अस्ति। परन्तु ये प्रश्नकर्तारः सन्ति तेषां कृते उत्तरं वक्तुम् अवसरः नास्ति, एतत् ध्यातव्यम्। ये प्रश्नकर्तारः सन्ति तेषां कृते उत्तराणि वक्तुम् अवसरः नास्ति। अन्ये ये प्रतिभागिनः सन्ति ते सर्वे अपि उत्तराणि वक्तुं शक्नुवन्ति। यदि उत्तरं सम्यक् अस्ति तर्हि महोदया उत्तमम् इति प्रतिपुष्टिं यच्छति। तदनन्तरं वयम् अग्रे सरामः। यदि प्रश्नस्य उत्तरम् अपूर्णम् अस्ति तर्हि महोदया तस्य समाधानं करिष्यति। अनेन प्रकारेण 5 चक्राणि भविष्यन्ति। एकस्मिन् चक्रे एकमेव प्रश्नं करिष्यति एकः अध्येता। अस्तु, इदानीम् अहं के ते 5 प्रश्नकर्तारः तेषाम् अहं नामानि क्रमशः वदामि। आदौ अस्ति अर्चना वर्मा, तदनु अंकिता जी अस्ति, तदनन्तरं सुमा महोदया, तदनु अलका महोदया, अनन्तरम् अस्ति मोहन महोदयः। अस्तु, इदानीम् अहं अर्चना वर्मा महोदयाय निवेदयामि स्वप्रश्नम् उपस्थापयतु इति। दयाराम जी अपना माइक म्यूट करें। अभी अन्ये कृपया म्यूट कुर्वन्तु। अर्चना वर्मा। आम, हरि ओम। मम ध्वनिः श्रूयते वा? आं, श्रूयते। नमः सर्वेभ्यः, नमः सभायै। मम प्रश्नः वर्तते, मम पूर्वं सूत्रं किम् आसीत्? मम सूत्रम् आसीत् अनुस्वारस्य यै परसवर्णः इति। प्रथमः प्रश्नः वर्तते, अनुस्वारस्य यै परसवर्णः इत्यत्र कति पदानि सन्ति? सर्वेभ्यो नमस्काराः। यथा अर्चना भगिन्या प्रश्नः पृष्टः, अनुस्वारस्य यै परसवर्णः इत्यत्र कति पदानि सन्ति? अस्मत्सु अस्य उत्तरं यः कश्चन अपि दातुम् इच्छति सः कृपया अन्म्यूट् करोतु, ततः मया एकस्य नाम वदिष्यते, सः उत्तरं दास्यति। ये केऽपि दातुम् इच्छन्ति ते एकवारम् अन्म्यूट् कुर्वन्तु, येन ज्ञायेत के दातुम् इच्छन्ति। अनुस्वारस्य यै परसवर्ण इत्यत्र कति पदानि सन्ति? ब्रह्म इन्दर्जी, भवन्तः एतस्य उत्तरं यच्छन्तु। नमस्कारः। हेलो, नमस्कारः। आं, नमस्कारः, वदन्तु। अनुस्वारस्य यै परसवर्णः इत्यनेन सूत्रेण 3 पदाः सन्ति। अनुस्वारस्य एकं पदं, यै द्विपदं, परसवर्णः 3 पदम्।
एवं प्रकारेण अत्र पदत्रयं वर्तते। अनुस्वारस्य इति एकं पदं, यै इति द्वितीयं पदं, पुनः परसवर्णः इति तृतीयं पदं। बहु सुन्दरम् उत्तरितम्। अत्र अनुस्वारस्य इत्यत्र षष्ठी विभक्तिः विद्यते। यै इति सप्तम्यन्तं पदं, परसवर्णः इति प्रथमान्तं पदम्। अग्रिमं प्रश्नं स्वीकुर्मः। मम द्वितीयः प्रश्नः वर्तते, सूत्रे परसवर्णः इत्यत्र भगिनी शृणोतु। एकस्मिन् चक्रे एकमेव प्रश्नं प्रष्टुं शक्नोति। इदानीम् अंकिता भगिनी प्रश्नं पृच्छेत्। अस्तु, नमो नमः। मम प्रथमः प्रश्नम् अस्ति, जलां जशो अन्ते इत्यत्र सन्धिविच्छेदः कथं भवति? नमस्कारः अंकिता जी। भवत्याः प्रश्नः अस्ति, झलां जशो अन्ते इत्यत्र सन्धिविच्छेदः कथं भवति? एतस्य उत्तरं कः कः दातुम् इच्छति? कृपया सूचयन्तु अनम्यूट् कृत्वा। दयाराम सरोज महोदय, भवन्तः यच्छन्तु अस्य उत्तरम्। दयाराम श्रूयते? भवता माइक अनम्यूट आसीत्। आम्, अन्या का उत्तरितुम् इच्छति? यः उत्तरितुम् इच्छति सः एव अनम्यूट कुर्यात्, येन अहं द्रष्टुं शक्नुयाम कः कः उत्तरितुम् इच्छति। आम्, पुष्पाञ्जलि महोदय, भवती उत्तरितुम् इच्छति? आं महोदय, नमो नमः। आम्, वदन्तु तर्हि। झलां इति सूत्रे त्रिपदाः सन्ति, यथा झलां जसः अन्ते च। मैम महोदय शब्दं ध्वनि न आयाति। आम्, पुष्पाञ्जलि भगिन्या बहु सुन्दरम् उत्तरितम्। झलां जशो अन्ते इत्यत्र सन्धिविच्छेदः भवति। झलां इति इत्यत्र तु सन्धि नास्ति एव। पुनः जशो अन्ते इति विद्यते, अत्र सन्धिकार्यं जातम् अस्ति। जशः अस्ति, पुनः अन्ते अस्ति। जशः इत्यत्र जश् इति प्रत्याहारस्य षष्ठ्यन्तं रूपम् इति। अस्तु, तर्हि अस् प्रत्यये जाते सति पुनः जश् प्रत्ययः यदा भवति, जश् झलां जशो अन्ते इत्यत्र जश् इति सकारान्तेन पदेन जश् विभक्तिः भवति बहुवचनान्तं। तत्र जकारस्य इति संज्ञा भवति, पुनः अस् इति अवशिष्यते। पुनः वयं यदा ऋत्वादिकं कार्यं कुर्मः तदानीं रुविधानानन्तरं जशस् इत्यस्य जशर् इति भवति। पुनः अकारः अस्ति, पुनः रु इत्यस्य रकारः, पुनः अन्ते इत्यस्य अकारः। अतः अतोरुरप्लुतादप्लुते इत्यनेन उत्त्वे कृते पुनः गुणे कृते एङ्गापदान्तादति इत्यनेन पूर्वरूपे च कृते जशो अन्ते इति पदं निष्पद्यते। एवं प्रकारेण अत्र सन्धिकार्यं ज्ञेयम्। अस्तु, अग्रिमः प्रश्नः। साम्प्रतं सुमा भगिनी प्रश्नं पृच्छेत्। नमो नमः। तुल्यास्य प्रयत्नं सवर्णम्, एतस्य सूत्रस्य स्वरूपं स्पष्टीकरोति वा? नमस्कारः सुमा भगिनी। भवत्याः प्रश्नः अस्ति, तुल्यास्य प्रयत्नं सवर्णम् इत्यस्य स्वरूपं स्पष्टीकुर्मः इत्युक्ते अत्र पदं किं, तस्य तत्र यदि समासः अस्ति चेत् किं, कः समासः विद्यते इति सर्वं वक्तव्यम्। एतस्य उत्तरं कः दातुम् इच्छति? कृपया अन्म्यूट् कृत्वा सूचयन्तु। के दातुम् इच्छन्ति अस्य उत्तरं? तुल्यास्य प्रयत्नः सवर्णः इत्यत्र एतस्य तुल्यास्य प्रयत्नं सवर्णम् इत्यस्य स्वरूपं किम्? आं, शुभा भगिनी, भवती उत्तरितुम् इच्छति खलु? आं महोदय। वदन्तु शुभाजी। अस्य 4 पदानि सन्ति। तुल्य आस्य प्रयत्नं सवर्णम् इति।
इत्यर्थे समानः इति अर्थः। आस्य इत्यर्थे उच्चारणस्थानं, प्रयत्नम् इत्यर्थे बाह्य आभ्यन्तर प्रयत्नं, सवर्णम् इत्यर्थे उच्चारणस्थानं प्रयत्नं च समानः भवति इति। धन्यवादः शुभा भगिनी, बहु सुन्दरः प्रयासः वर्तते। अत्र तुल्यास्य प्रयत्नं सवर्णम् इति द्विपदात्मकं सूत्रं भवति। तुल्यास्य प्रयत्नम् इति एकं पदं, सवर्णम् इति द्वितीयं पदं भवति। तुल्यास्य प्रयत्नम् इति यत् प्रथमं पदमस्ति तत् समस्तं भवति। अत्र आस्यञ्च प्रयत्नञ्च इति आस्य प्रयत्नौ इत्येवं पूर्वं समासः विद्यते, इतरेतर योगद्वन्द्वसमासः। पुनः तुल्यौ आस्य प्रयत्नौ यस्य तत् तुल्यास्य प्रयत्नम् इत्येवम् अत्र अन्यपदार्थः वर्णजालम् इति स्वीक्रियते। अतः यस्य वर्णस्य येन वर्णेन तुल्यौ आस्य प्रयत्नौ तौ परस्परं मिथः सवर्णसंज्ञकौ भवतः। अत्र आस्य पदेन उच्चारणस्थानानि गृह्यन्ते। आस्य शब्दस्य अर्थः भवति आस्ये भवः आस्यः इत्युक्ते मुखे भवः, मुखे यत् यत् भवति इत्युक्ते उच्चारणस्थानानि सन्ति तस्य कृते आस्य पदम् अस्ति। अतः आस्य पदेन उच्चारणस्थानानि गृह्यन्ते। पुनः प्रयत्नशब्देन अत्र यद्यपि यत्नः द्विविधः सामान्येन, किन्तु अत्र प्रयत्न शब्दः लिखितः वर्तते, प्रकृष्टः यत्नः प्रयत्नः, तेन अत्र आभ्यन्तरः एव प्रयत्नः गृह्यते। अतः उच्चारणस्थानानि पुनः आभ्यन्तर प्रयत्नाश्च यस्य वर्णस्य येन वर्णेन तुल्यं भवति तयोः मिथः सवर्णसंज्ञा भवति, परस्परं सवर्णसंज्ञा इति अस्य स्वरूपम् अस्माभिः द्रष्टुं शक्यः। अन्यः प्रश्नः? इदानीम् अलकाजी प्रश्नं पृच्छेत्। नमः सर्वेभ्यः। मम सूत्रमस्ति षष्ठोटि। षष्ठोटि इत्यस्य सन्धिविच्छेदः कथं भवति? नमो नमः ममताजी, लताजी, बहु सुन्दरः प्रश्नः अस्ति। षष्ठोटि इत्यत्र सन्धिकार्यं कथं भवति इत्युक्ते सन्धिविच्छेदः कः, तत्र पदानि कानि? अस्मत्तु के अस्य उत्तरं दातुम् इच्छन्ति? आं कृपया संसूचयन्तु अन्म्यूट् कृत्वा। महोदय हिमांशुजी भवान् वक्तुम् इच्छति? महोदय अहम्। अर्चना जी भवत्याः प्रश्नः अस्ति खलु? भवत्याः कृते अवकाशः नास्ति। हिमांशु जी वदिष्यन्ति, वदन्तु हिमांशु जी। प्रणामः। षष्ठोटि त्रिपदान्तकम् इदं सूत्रं। शः इति षष्ठ्यन्तं, शः इति प्रथमान्तम्, अटि इति सप्तम्यन्तम् इति सूत्रस्य स्वरूपम्। बहु सुन्दरं हिमांशु जी। अत्र अस्माभिः दृष्टं षष्ठोटि इत्यत्र शः पुनः छः पुनः अटि इत्येवं विग्रहः भवति। पुनः यदा वयं पृथक्तया लिखामः शः इति तदानीं तु विसर्गः भवति, किन्तु यदा छकारेण सह योजयामः तर्हि ङस् विभक्तिः अस्ति। तत्र ङकारस्य इतसंज्ञा, शकारानन्तरं ङस् विभक्तिः, पुनः ङकारस्य इतसंज्ञा अस् भवति। शस् इति रूपम् अस्ति। अतः यदा शस् अनन्तरं छः भवति, छकारः अस्ति चेत् स्तोश्चुनाश्चु इत्यनेन शकारस्य छकारः, सकारस्य शकारादेशः, अतः शश्च इति। पुनः छकारानन्तरं सुप्रत्ययः अस्ति, पुनः अटि अस्ति, अतः छकारे इदानीम् अकारः उच्चारणार्थः विद्यते। अतः विसर्गविधानात् पूर्वं यदा सु इत्यस्य रु आदेशः भवति तदानीम् अकारानन्तरं रु विद्यते अत्र, पुनः अटि इत्यस्य अकारः। अतः पुनरपि अतोरोरप्लुतादप्लुते इत्यनेन उत्वे कृते रु इत्यस्य उकारादेशः पुनः गुणादेशः, अतः छो इति जातं। पुनः एङ्गः पदान्तादति इत्यनेन पूर्वरूपे कृते
छोटी इति रूपं भवति। एवं प्रकारेण शश छोटी इति शब्दः अस्मत् पार्श्वे आगच्छति। अस्तु, अन्यः प्रश्नः? मैम अभ्यंतर में भेद है, वाह्य अभ्यंतर और अभ्यंतर में ये पूर्ण रूप से बताइए ना। किं दयाराम महोदय किं वदन्ति? अभ्यंतर में दो भेद है, एक वाह्य अभ्यंतर है, एक जो है ऐसे करके है, उसका वर्णन है। आम्, एतस्य चर्चा इदानीं भविष्यति। इदानीं सुमा भगिन्याः प्रश्नः अस्ति, तत्र अस्माभिः द्रक्ष्यते। अस्तु, सम्प्रतं मोहनमहोदयः प्रश्नं पृच्छेत्। नमो नमः। मम प्रश्नमस्ति, विसर्जनीयस्य सह एतेन सूत्रेण विसर्जनीयस्य स्थाने सकारादेशः कस्मिन् परे भवति? नमो नमः मोहन महोदय। भवतः प्रश्नः अस्ति, विसर्जनीयस्य सः इत्यत्र कस्मिन् परे विसर्जनीयस्य सकारादेशः इत्युक्ते किं निमित्तं भवति विसर्जनीयस्य सकारादेशे? एतस्य उत्तरं कः दातुम् इच्छति? आम्, अहं दातुम् इच्छामि। हिमांशु जी भवत्याः कृते। आम्, पंकज जी भवन्तः वदन्तु। पंकज जी वदिष्यन्ति। विसर्जनीयः स महोदय तो खर परे मुद्दा खर प्रत्याहार परे यदि भविष्यति तदा विसर्गस्य स्थाने सकार सकार आदेशः भवति इति। बहु सुन्दरं। खरि पदे विसर्जनीयस्य स्थाने सकारादेशः क्रियते। अत्र खरवसानयोः विसर्जनीयः इति सूत्रेण खर इति पदम् आयाति। अस्तु, अग्रिमः प्रश्नः। इदानीम् एकं चक्रं समाप्तम् अस्ति, अतः द्वितीयचक्रम् इतः प्रारभते। इदानीं प्रश्नं पृच्छेत् अर्चना वर्मा जी। मम द्वितीयः प्रश्नः द्वितीयचक्रे अस्ति। सूत्रे परसवर्णः इत्यत्र का विभक्ति वर्तते, तेन को अर्थः निष्पद्यते इति? आम्, अर्चना जी नमस्कारः। भवत्याः प्रश्नः अस्ति, अनुस्वारस्य यै परसवर्णः इत्यत्र परसवर्णः इत्यत्र का विभक्तिः, तेन अस्माभिः कः अर्थः स्वीक्रियते? अस्य उत्तरं कः दातुम् इच्छति? शुभा भगिनी। अन्यः कः? अनुस्वारस्य यै परसवर्णः इत्यत्र परसवर्ण इत्यत्र का विभक्तिः? अन्यः कश्चन? पुष्पांजलि जी अस्ति, शुभा भगिनी अस्ति। अन्यः कः इच्छति? अहं ब्रह्मेन्द्र महोदय। ये इदानीं यावत् न उत्तरितवन्तः, तेषु कोऽपि? अस्तु, तर्हि ब्राह्म जी उत्तरिष्यति। आम्, वदन्तु ब्राह्म महोदय, वदन्तु भवान्। परस्वर्णः इत्यनेन पदं प्रथमान्तः पदं परस्वर्णः इत्यर्थः अनुस्वारस्य यै परस्वर्णः अनुस्वार स्थाने यै परनिमित्ते परस्वर्ण आदेशः क्रियते। केन वर्णः परस्वर्णः इत्यनेन शान्तः इति संधि अशान्तः इति रूपं शां प्लस् तः इति संधि विग्रहे। यावान् प्रश्नः अस्ति तावानेव उत्तरं भवेत्। अस्तु, परसवर्णः इत्यत्र का विभक्ति, पुनः तेन कः अर्थः लभ्यते, एतावदेव। उदाहरणादिकं वयं पुनः अपि चर्चयिष्यामः। परस्वर्णः प्रथमान्तपदम्, तेन कः अर्थः? तेन अर्थः परस्वर्णः क्रियते। आम्, बहु सुन्दरं। परसवर्ण क्रियते इत्युक्ते परसवर्ण इति प्रथमान्तपदेन आदेशलाभः भवति, परसवर्णः आदेशः भवति। धन्यवादः ब्राह्म महोदय। पुनः परसवर्ण इत्यत्र परस्य सवर्णः इत्युक्ते यै परे परसवर्णः करणीयः, अतः यै इत्यस्य सवर्णादेशः भवति अनुस्वारस्य स्थाने। अस्तु, अग्रे चलामः। अग्रिमः प्रश्नः।
साम्प्रतम् अंकिता भगिनी प्रश्नं पृच्छेत्। मम प्रश्नः अस्ति जलां जशो अन्ते इति सूत्रं कस्य अधिकारे आगच्छति तथा तस्य अधिकारक्षेत्रं किम्? अस्तु, नमस्कारः अंकिता जी। अस्य उत्तरं कः वक्तुम् इच्छति? अनुस्वारस्य जलां जशु अन्ते इति कस्य अधिकारक्षेत्रे आगच्छति, पुनः तस्य अधिकारः यत् किमपि अधिकारसूत्रम् अत्र अस्ति तस्य अधिकारः कुत्र आरभ्य कुत्र पर्यन्तं गच्छति? कः अस्य उत्तरं दातुम् इच्छति? दयाराम महोदय, भवान् वक्तुम् इच्छति वा? मैम ये अजंत पुल्लिंग, अजंत स्त्रीलिंग, अजंत नपुंसक, फिर इसी तरीके से है अजंत करके कई यानी 12 या है, ये विस्तार से जानना चाहता हूँ मैं। तस्य चर्चा करिष्यते। तत्तु षड्लिङ्गप्रकरणस्य विषयः खलु। अस्माभिः षड्लिङ्गप्रकरणे विस्तरेण ज्ञास्यते। अस्तु, दीपाली जी अस्य उत्तरं दातुम् इच्छन्ति? आम् इच्छति। अत्र तु पदस्य इत्यस्य अधिकारः चलति। तस्य अधिकारः कुत्र आरभ्य कुत्र पर्यन्तम्? एतस्य उत्तरं कः दातुम् इच्छति? पदस्य इत्यस्य अधिकारः अस्ति, सत्यं। कश्चन इच्छति? रिङ्कु भगिनी, भवती इच्छति? आं महोदय। वदन्तु कृपया। जलां जशोन्ते इत्यत्र पदस्य इति सूत्रस्य अधिकारम् आयाति। पदस्य इत्यस्य सूत्रसङ्ख्या वर्तते 8 अध्यायस्य प्रथमपादस्य 16तमसूत्रम्। इतोपि इत्यस्य अधिकारम् आयाति 8 अध्यायस्य तृतीयपादस्य 55तमसूत्रपर्यन्तम् इति। बहु सुन्दरम्। अस्य अधिकारक्षेत्रम् अस्माभिः दृष्टं। धन्यवादः रिङ्कु भगिनी, बहु शुद्धम् उत्तरितम्। अन्यः प्रश्नः? अस्तु, एकं निवेदनम् अस्ति। प्रश्नकरणात् पूर्वं सूत्रस्य नामोच्चारणं करणीयम्। अधुना प्रश्नं पृच्छेत् सुमा महोदय। किञ्चित् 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 अपेक्षा कुर्वन्तु। मम सूत्रमस्ति तत्र यत्नः तस्य भगिनी किञ्चित् तिष्ठतु। हरि ओम्, पृच्छामि वा? अन्य काचित् समस्या जाता अस्ति, किञ्चित् तिष्ठतु। अस्तु। वदन्तु सुमा भगिनी, वदतु। अस्तु, तुल्यस्य प्रयत्नं सवर्णं तत्र यत्नः द्विविधाः सन्ति इति भवती उक्तवती। तस्य विवरणं दातुं अहं ज्ञातुम् इच्छामि। धन्यवादः सुमा भगिनी। भवत्याः प्रश्नः अस्ति यत्नः द्विविधः। तर्हि यत्नः द्विविधः इत्युक्ते कः भेदः वर्तते यत्नस्य इति भगिन्याः प्रश्नः अस्ति। पुनः तस्यापि यदि अवान्तरभेदः अस्ति चेत् वयं तस्यापि उल्लेखं कर्तुं शक्नुमः। अस्य उत्तरम् अस्मत्सु कः दातुम् इच्छति? कृपया अन्म्यूट् कृत्वा सूचयन्तु। महोदय, अहं दास्यामि। गायत्री भगिनी, भवती वदतु। नमस्कारः। नमस्कारः महोदय। यत्नः द्विधा अस्ति। यत्नः आभ्यन्तरो बाह्यश्च। आभ्यन्तरः पंचधा: स्पृष्ट, ईषद् स्पृष्ट, बिभृत्, ईषद् बिभृत्, संवृत्त। स्पृष्ट अन्य व्याख्या कर्तुम् इच्छामि। स्पृष्ट किमस्ति वदामि वा? केवलं व्याख्यानम् अपेक्षितं? सुमा भगिनी वदिष्यति किम् अपेक्षितं? सुमा भगिनी, व्याख्यानम् अपेक्षितम् अथवा उल्लेखः अपेक्षितः? केवलं व्याख्यानं न, केवलं स्पृष्ट कः वर्णः आगच्छति। आं, वदन्तु गायत्री भगिनी। स्पृष्टवर्णः अस्पर्शानां कः से म तक पर्यन्तं स्पृष्टवर्णः अस्पर्शानां वर्णः आगच्छति। स्पृष्ट प्रयत्ने
अन्तः स्पर्शवर्णानाम् आगच्छति क से लेके म तक। ईषदुत्कृष्ट अन्तस्थानां तत्र चत्वारः वर्णाः य व र ल। ईषद् विभृत् किम्? ईषद् विभृत् उष्माणां श श श ह त्रयः श और ह अत्र आगच्छन्ति। विभृत् स्वराणां सर्वे स्वर अत्र आगच्छन्ति विभृत्। संवृत्त ह्रस्वस्य अवर्णस्य प्रयोगे संवृत्तम्, अपि तु प्रक्रियादशायां तु विभृतमेव। अत्र अभ्यन्तर प्रयत्न पञ्चधा सन्ति। बाह्याश्च प्रयत्न एकादश। किं किं? प्रथम विवार, तन्वार, श्वास, नाद, घोष, अघोष, अल्पप्राण, महाप्राण, उदात्त अनुदात्त स्वरित अत्र अस्ति। विवार किं? खरो विवार श्वास अघोषश्च। खर प्रत्याहारे 1 2 वर्ण प्रथम क ख प्रथम आगच्छति। खरो विवार श्वास अघोषश्च और संवार हस संवार नादा घोषश्च। अल्पप्राण महाप्राण। अल्पप्राण किमस्ति? वर्णानां प्रथम तृतीय पंचमा यण अल्पप्राणा विद्यन्ते। महाप्राण वर्णानां द्वितीय चतुर्थौ सलश्च महाप्राणा। स्वर त्रयः ह्रस्व दीर्घ प्लुत। यदि वैदिक वयं पश्यामः तर्हि उदात्त अनुदात्त स्वरित ह्रस्व दीर्घ प्लुत। अत्र भेदाः बहु अधिकं सन्ति। धन्यवादः गायत्री भगिनी। बहु विस्तृततया प्रयत्न विवरणम् अस्मत् पुरस्तात् भगिन्या कृतं, तदर्थं बहुशः धन्यवादः। पुनः उदात्त अनुदात्त स्वरित इति बाह्यप्रयत्नः अपि अचां भवति, इत्युक्ते सामान्येन अचां भवति इति अस्माभिः ज्ञातं। इत्युक्ते पुनः मया चिन्त्यते एतावता अस्माकं प्रयत्नस्य स्पष्टता अस्ति, अतः अग्रिमं प्रश्नं स्वीकुर्मः। साम्प्रतम् अलका भगिनी प्रश्नं पृच्छेत्। सूत्रमस्ति षष्ठोटि। मम द्वितीयः प्रश्नः अस्ति, षष्ठोटि इत्यत्र अट् प्रत्याहारे के वर्णाः आगच्छन्ति? आम्, षष्ठोटि इत्यत्र अटि इति यत् उक्तं तत्र अटि परे अत्र अट् प्रत्याहारे के वर्णाः आयान्ति इति भगिन्याः प्रश्नः। अस्य उत्तरम् अस्मत् शुका का दातुम् इच्छति? शुभा भगिनी, अन्यः कः? कमलिनी नाथ महोदय, भवती वदतु। आं महोदय। अ इ उ रिल् रि ए ओ ऐ औ हय बर इति। आं, सुन्दरं, धन्यवादः कमलिनी भगिनी। एवं प्रकारेण अटि प्रत्याहारे अच वर्णाः पुनः ह य वर एते वर्णाः आयन्ति इति अस्माभिः दृष्टम्। अग्रिमः प्रश्नः। अधुना मोहन महोदयः प्रश्नं पृच्छेत्। मम सूत्रमस्ति विसर्जनीयस्य सह। मम द्वितीयं प्रश्नमस्ति पयः क्षरति। एतस्मिन् उदाहरणे विसर्जनीयस्य परे खरवर्णः ककारः अस्ति, तर्हि अत्र विसर्जनीयस्य स्थाने सकारादेशः किमर्थं न जातः? नमस्काराः मोहन महोदय। एतेषां प्रश्नः अस्ति, विसर्जनीयस्य सः इत्यनेन खरि परे विसर्गस्य सकारादेशः क्रियते, तथापि अत्र वयं पश्यामः पयः क्षरति इति विद्यते। पयः क्षरति, क श संयुक्तः क्ष इति। अतः पयः इत्यत्रापि ककारः खर् प्रत्याहारे आयाति। तर्हि खरि परे अत्र विसर्गस्य सकारादेशः किमर्थं न जातः इति एतेषां प्रश्नः। अस्य उत्तरम् अस्मत्सु कः दातुम् इच्छति? ब्राह्मण महोदय, भवान् दातुम् इच्छति? पयाक्षरति इत्येन
अहं न जानामि। अस्तु, पश्यन्तु अत्र किम् अस्ति। अत्र यत् सूत्रं प्रवर्तते तत् सूत्रम् अस्माकं लघुसिद्धान्तकौमुद्यां नागतम् आसीत्। अतः वयं पश्यामः अत्र अस्माकम् अन्म्यूट् अल्पम् अस्ति, नास्ति एव। पश्यन्तु किम् अस्ति, एकं सूत्रम् अस्ति शर्परे विसर्जनीयः। तेन किम् उच्यते, यदा खर् प्रत्याहारः विसर्गानन्तरं खर् प्रत्याहारः, किन्तु ततः परम् अपि शर् प्रत्याहारस्थः कश्चन वर्णः, तर्हि विसर्गस्य विसर्गः एव तिष्ठति। इत्युक्ते खर् शर् परे खरि परे अत्र वयं पश्यामः ककारः यद्यपि खर् प्रत्याहारे आयाति, किन्तु ततः परं शकारः अस्ति, मूर्धन्यशकारः। मूर्धन्यशकारश्च शर् प्रत्याहारे अस्ति, अतः अत्र शर् परे खर् अस्ति। इत्युक्ते तादृशः खर् अस्ति यतः परे अपि शर् प्रत्याहारस्थः वर्णः विद्यते। अतः तदर्थं सिद्धान्तकौमुद्याम् एतत् सूत्रम् उल्लिखितं विद्यते। शर् परे विसर्जनीयः इत्यनेन पयः क्षरति इत्यत्र शर् परे खरि परे विसर्गस्य विसर्ग एव आदेशः। अतः एतद् विसर्जनीयस्य सः इत्यस्य अपवादभूतं सूत्रं भवति। तस्य इत्युक्ते क्षेत्रे संकोचन करोति, सर्वत्र खर् परे विसर्जनीयस्य सः प्राप्तं, किन्तु शर् परे खर् अस्ति चेत् अनेन अतिरिक्तविधानं क्रियते विसर्गस्य विसर्गादेशरूपम्। अस्तु, अग्रिमं प्रश्नं स्वीकुर्मः। साम्प्रतं द्वितीयचक्रस्य प्रश्नः समाप्तो अभूत्। तृतीयचक्रस्य प्रथमं प्रश्नं अर्चना महोदया पृच्छेत्। तृतीयचक्रस्य तृतीयः प्रश्नः वर्तते, अनुस्वारस्य यै परसवर्णः मध्ये अनुस्वारस्य परसवर्णः आदेशः कस्मिन् परे भवति इति। आम् अर्चना भगिनी, भवत्याः प्रश्नः अस्ति अनुस्वारस्य यै परसवर्णः इत्यत्र अनुस्वारस्य परसवर्णादेशः अस्ति। सत्यं, परसवर्ण इति प्रथमान्तपदं दृष्ट्वा अस्माभिः ज्ञातं, किन्तु कस्मिन् परे किं निमित्तं मत्वा अनुस्वारस्य परसवर्णादेशः क्रियते? अस्य उत्तरम् अस्मत्सु कः दातुमिच्छति? आं महोदय। अन्य कः दातुमिच्छति? अहमपि महोदय। पुष्पाञ्जलि भगिनी वदेत्। आं महोदय। अनुस्वारस्य यै परसवर्णे यै परे परसवर्ण आदेशः भवेत्। यै प्रत्यय। धन्यवादः, बहु सुन्दरम् उत्तरितं। यै परे परसवर्ण आदेशः अस्ति, यतोहि यै इत्यत्र सप्तमी विभक्तिः वर्तते। सप्तमी इत्यत्र वयं जानीमः तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा सहकारेण फलितार्थमेतदायाति परे इत्यर्थः लभ्यते। अतः यै प्रत्याहारे परे अनुस्वारस्य परसवर्णादेशः। अग्रिमः प्रश्नः। अधुना अंकिता जी प्रश्नं पृच्छेत्। अस्तु, सूत्रम् अस्ति जलां जशो अन्ते। मम प्रश्नः अस्ति जलां जशो अन्ते इति सूत्रे स्थानिबोधकस्य पदस्य ज्ञानं कथं भवति? धन्यवादः अंकिता भगिनी, भवत्याः प्रश्नः अस्ति झलां जशो अन्ते इत्यत्र कस्य स्थाने आदेशः भवति इति अस्माभिः कथं ज्ञायते, कथं स्थानी निश्चयः भवति इति। अस्य उत्तरं कः दातुमिच्छति? अहं महोदय। गायत्री। पंकज जी भवान् वदतु। उक्तवती अस्ति एकवारं। हाँ महोदय, सूत्रे महोदय स्पष्टम् अस्ति यत् झलां जलस्य स्थाने जश् आदेशः भवति, यथा सूत्रे अपि स्पष्टमस्ति झलां जशो अन्ते झल इति षष्ठ्यन्तं पदं। तो
जलस्य स्थाने। अस्तु पंकजी, बहु सुन्दरम् उत्तरम्। अस्य इतोपि कश्चन, गायत्री जी भवती अपि वदतु। अहमपि झलाम् अत्र यस्य प्रथमान्तम् अन्ते सप्तम्यम्। अन्येषां पदानां निरूपणं न करणीयं, केवलं स्थाननिश्चयः कथं भवति इति संक्षेपेण। झलां षष्ठ्यन्तं झलां स्थाने, अत्र स्थानं झलां स्थाने जस् आदेशः भवति। आम्, अस्तु, सम्यक्। अत्र किमपि योजयितुम् इच्छन्ति ब्राह्म महोदय? जी, जलां जशोऽन्ते इत्यनेन सूत्र पदान्त झल इत्यास्थाने जशा आदेशः पदसंज्ञः क्रियते, तदनन्तरं पदान्त मिल्यते। सुप्तिगन्तम् इत्यनेन सूत्रेण पदसंज्ञा विधायकः स्वादिष्करणस्थाने इत्यनेन सूत्रेण पदसंज्ञा विधाय पदान्ते यद् यल मिलिते तद् यश आदेशः क्रियते। धन्यवादः ब्राह्म महोदय। अस्तु, मन्ये अस्माकम् उत्तरं पूर्णम् अस्ति। अत्र पदस्य इत्यस्य अधिकारः आयाति, अस्माभिः पूर्वमपि चर्चितम्। अतः पदान्तस्य झलः स्थाने आदेशः। पुनः झलः स्थाने इति कथं निश्चयः? झलः इति षष्ठ्यन्तं पदम्, अतः षष्ठी स्थाने योगा इति सूत्रेण स्थाने इति पदं तत्र सम्बध्यते। अतः झलां पदान्तस्य झलां स्थाने आदेशः भवति। पदान्त झलां स्थाने आदेशः। अस्तु, अग्रिमः प्रश्नः। साम्प्रतं सुमा भगिनी प्रश्नं पृच्छति। तुल्यस्य प्रयत्नं सवर्णं सूत्रेऽस्मिन् आस्य इति पदस्य औचित्यं किम्? बहु सुन्दरः प्रश्नः अस्ति। तुल्यस्य प्रयत्नं सवर्णम् इत्यत्र आस्य इति पदस्य औचित्यं किम् इत्युक्ते, यदि आस्य इति पदं न स्थापयामः चेत् का हानिः? अस्य उत्तरम् अस्मत्सु कः दातुम् इच्छति? आम्, शुभा भगिनी भवती उत्तरे। भवत्याः माइक् सर्वप्रथमम् उद्घटितम्, उत्तरन्तु। शुभा भगिनी। अत्र आस्य इति पदेन उच्चारणस्थानं दातुं शक्यते। उच्चारणस्थानं भवति एतत्। अस्तु, अत्र कश्चन किमपि योजयितुम् इच्छति वा? आम् महोदय। आम्, कमलिनी जी वदतु पूर्वम्। अल्पादि उच्चारणस्थानं। शेखर जी, अन्यदपि किमपि योजयितुम् इच्छन्ति ब्राह्म महोदय? अहमपि जी। आं, वदन्तु कृपया। तुल्यस्य प्रयत्नं स्वर्णम् इत्यनेन सूत्रेण अस्या पदं किं प्रयोजनम्? थोड़ी सी व्याख्या देना, थोड़ी सी व्याख्या से पता चलेगा अगर आपके। वदन्तु, चिंता नहीं, वदन्तु। जैसे ईदैतो कंठतालु, ईदैतो कंठतालु, ए उच्चारण स्थान कंठतालु, अ उच्चारण स्थान कंठः, अ उच्चारण स्थान कंठ, ईदैतो कंठतालु। तेन अकंठः एक कंठस्थान तुल्या वर्तते, तालुस्थान अधिका वर्तते। तेन स्वर्णसंज्ञा न क्रियते। किं कारण? अस्या मुखे सामान्य उच्चारणस्थान भवति, तेन ही स्वर्णसंज्ञा क्रियते। यथा क कंठस्थानः, ङ कंठस्थान अनुनासिका अधिक वर्तते, अनुनासिका बाह्यस्थानः, ग कंठस्थान क कंठस्थान मुखे सामान्य वर्तते। अतः तुल्यास्य प्रयत्नम् अस्या इति पदग्रहणं क्रियते। बहु सुन्दरं ब्राह्म महोदय, उत्तरस्य बहु सुन्दररूपेण पूर्तिः कृता। अत्र वयं दृष्टवन्तः आस्य इति पदस्थापनेन यावत् स्थानसाम्यम् एव गृह्यते। यदि कश्चन अंशः इत्युक्ते एकः अंशः तत्र उच्चारणस्थानरूपं यदि अधिकः भवति, यथा एभिः उदाहरणं दत्तम्, इकारस्य एकारस्य च कंठतालु इति एकारस्य वर्तते। अतः एक कंठः इति अधिकम् उच्चारणस्थानम्, अतः यावत् स्थानसाम्यं न भवति चेत् सवर्णसंज्ञा न भवति। किन्तु आस्य ग्रहणेन मुखे भवः इत्युक्ते आस्ये भव उच्चारणस्थानानि एव गृह्यन्ते। नासिका पुनः आस्यात् बहिर्भूता,
अतः ककार ङकारयोः यद्यपि ङकारस्य कण्ठनासिका उच्चारणस्थानं भवति तथापि नासिकाधिक्यात् अपि तत्र सवर्णसंज्ञा भवति यतोहि आस्य ग्रहणेन नासिकायाः ग्रहणं न भवति। धन्यवादाः एते। अग्रिमः प्रश्नः। अधुना अलकाजी प्रश्नं पृच्छेत्। मम तृतीयप्रश्नः अस्ति चष्छोटी इति सूत्रस्य सामान्य अर्थः कः? अलका भगिन्याः प्रश्नः अस्ति षष्छोटी इत्यस्य सामान्यार्थः कः? एतस्य उत्तरम् अस्मत्सु कः दातुमिच्छति? अन्ये? हिमांशुजी भवन्तः वदन्तु। हिमांशुजी वदिष्यन्ति अस्य उत्तरम्। षष्ठोटी इत्यनेन सूत्रस्य सामान्यर्थः झयः परस्य झय प्रत्याहारपरे सस्य शकारस्य शकारः आदेशः वैकल्पिकः भवति अटि परे। उत्तरं पूर्णं वा अत्र कश्चन किमपि योजयितुम् इच्छति? अत्र किमपि योजयितुम् इच्छन्ति वा? अस्तु, मन्ये केऽपि योजयितुम्? आं, गायत्री भगिनी वदतु। वैकल्पिकशत्रुविधायकं सूत्रमस्ति। परे विकल्पेन भवति परे। उदाहरणं न दातव्यम्। अर्थं यदि किमपि योजनीयं चेत् कृपया योजयन्तु। हिमांशु भ्रात्रा बहु सुन्दरम् उत्तरं दत्तं। तत्र काचित् योजना करणीया चेत् कृपया वदन्तु। यथा वा इति अत्र कथं भवति, वा इति अर्थः कथं लभ्यते, पुनः झयः इति साक्षात् कुत्रापि झय भवति चेत् झयो यो अन्यतरस्यामः सूत्रस्य झय अत्र आगच्छन्ति। झय अन्यतरस्यामः अत्र अनुवृत्ति आगच्छति षष्ठोटी मध्ये। अन्यत् किमपि योजयितुम् इच्छन्ति हिमांशुजी? आं झय अन्यतरस्याम् इत्यस्य निमित्ति आयाति अन्यतरस्यां वैकल्पिक वा इत्युक्ते अन्यतरस्याम्। अन्यत्? अस्तु, एतत् आं वदन्तु। अत्र बहु सुन्दररीत्या अनुवृत्त्यादिकं ज्ञापितं, तथापि एकं योजयितुम् इच्छामि। अत्र वा पदान्तस्य इत्यतः पदान्तस्य इत्यपि आयाति। तस्य वचनविपरिणामः भवति पदान्तात् झयः इत्यस्यैव, इत्युक्ते पदान्तात् झयः परस्य शस्यैव छकारादेशः भवति अटिपरे इत्येवम् अस्माभिः ज्ञेयम्। अस्तु, अग्रिमः प्रश्नः। इदानीं मोहन महोदयः प्रश्नं पृच्छेत्। मम प्रश्नमस्ति संस्कृतवाङ्मये सर्पः सरति सर्पस्सरति इति उभयविधं रूपं दृष्टम्। अत्र सर्पस्सरति इति रूपं विसर्जनीयस्य सः इति सूत्रेण निष्पन्नम्, किन्तु सर्पः सरति इति विसर्गयुक्तं रूपं कथं निष्पन्नम्? धन्यवादः मोहन महोदय। एतेषां प्रश्नः अस्ति सर्पः सरति इत्येवं यदा विग्रहः अस्ति तदानीम् अस्माभिः विसर्जनीयस्य सः इत्यस्य चर्चा कृता। सकारः खर् प्रत्याहारे आयाति, अतः खरि परे सकारादेशः तु जातः, किन्तु विसर्गोऽपि श्रूयते। पुनश्च विसर्जनीयस्य सः इत्यनेन वैकल्पिकं विधानं न क्रियते। अतः तत्र सर्पः सरति इति विसर्गघटितं रूपं पुनः सकारघटितं रूपं, रूपद्वयं कथं दृश्यते? अत्र किं सूत्रं प्रवर्तते? अस्य उत्तरं के दातुम् इच्छन्ति? किं विशेषसूत्रम् अत्र प्रवर्तते इति उत्तररूपेण अस्य आयास्यति। के उत्तरितुम् इच्छन्ति? ब्राह्म महोदय। अन्यः कः?
सकारः कस्मिन् प्रत्याहारे इतोपि आयाति इति किञ्चित् चिन्तनीयं, पुनः शीघ्रम् अन्म्यूट् करणीयं। ब्राह्मं महोदयेन इत्युक्ते उत्तराणि दत्तानि, अतः अहम् अन्यं द्रष्टुम् इच्छामि। वदन्ति वा? सरति इति सकारः अपि विद्यते, तत्र अवधानपूर्वकं केन सूत्रेण अत्र वैकल्पिकं विधानं वदन्ति वा? वाशरी। हिमांशुजी, भवन्तः अन्म्यूट् कृत्वा उत्तरं न यच्छन्तु, साक्षात् आदेशस्य प्रतीक्षा करणीया खलु। अस्तु, भवन्तः एव वदन्तु, पुनः भवन्तः एव वदन्तु। वदन्तु हिमांशुजी, वाशरी इत्यस्य सङ्घटनं कुर्वन्तु किञ्चित्, तर्हि आनन्दः भविष्यति। वाशरी इति सूत्रमस्ति। वा इति अव्ययपदमस्ति, शरि इति सप्तम्यन्तम् इति द्विपदान्तकम् इदं सूत्रम्। शर्परे विसर्जनीयः इत्युक्ते विसर्जनीय अनुवृत्ति आयाति। शर्परे विसर्जनीयः। तदनन्तरं सूत्रस्य अर्थः भवति शरी विसर्गस्य विसर्गो वा वैकल्पिकं रूपम्। एकपक्षे तु विसर्जनीयस्य स इत्यनेन विसर्गः भविष्यति। तदनन्तरं वासरि इत्यनेन वैकल्पिकं सर् प्रत्याहारे श आयाति। तदनन्तरं सर्पस्सरति इति रूपं सिद्ध्यति। बहु सुन्दरं। पुष्पाञ्जलि भगिनी अत्र योजयितुम् इच्छति वा किमपि? नास्ति महोदय। अस्तु, बहु सम्यक्तया एतत् अनुवृत्त्यादिकं कृत्वा कथम् अर्थनिष्पत्तिः भवति। वाशरी इत्यस्य सूत्रस्य प्रवृत्त्या सर्पः सरति सर्पः सरति इति उभयविधं रूपम् अस्माभिः दृश्यते, यतोहि तेन विसर्गस्य विसर्गादेशः विधीयते विकल्पेन। पुनः विकल्पपक्षे उत्सर्गसूत्रं विसर्जनीयस्य सः इति सूत्रं प्रवर्तते, अतः उभयविधं रूपम्। अग्रिमः प्रश्नः। इदानीं चतुर्थं सत्रं प्रारभ्यते। प्रथमं प्रश्नं पृच्छति अर्चना वर्माजी। नमः सर्वेभ्यः। इदानीं चतुर्थं सत्रे मम चतुर्थः प्रश्नः वर्तते यत् अनुस्वारस्य यै परसवर्णः अस्मिन् सूत्रे च वर्गे यै परे अनुस्वारस्य परसवर्णः कः? बहु सुन्दरः प्रश्नः अस्ति अर्चना भगिनी। एतासां प्रश्नः अस्ति अनुस्वारस्य यै परसवर्णः इति अस्माकं सूत्रमस्ति। यय प्रत्याहारे बहवः वर्णाः आगच्छन्ति, किन्तु यय प्रत्याहारस्थः यदि चवर्गः अस्ति, अनुस्वारानन्तरं चवर्गः विद्यते यय प्रत्याहारस्थः, तदानीम् अनुस्वारस्य स्थाने परसवर्णरूपेण कः वर्णः उपयुज्यते इति। अस्य उत्तरं के दातुम् इच्छन्ति? अन्ये के? आदेशनिश्चायिका परिभाषा अपि आयास्यति। आं, शुभा भगिनी, भवती वदतु कृपया। ङ इति ङ भरति इति अस्ति वा? तत् आदेशेन आगमिष्यति। पुनः काचित् परिभाषा अत्र, इत्युक्ते परिभाषायाः सहकारः वा भवति अत्र आदेशनिश्चयाय? ब्राह्मं महोदय, भवन्तः योजयितुम् इच्छन्ति अत्र किमपि? परस्वर्णः यादेशः भवति परिभाषास्थाने अन्तरतमः। ये परस्वर्ण अनुस्वारः नासिकानुस्वारस्य स्थानः। च वर्गः नासिकास्थानस्य वर्णः य इत्यः नासिकास्थाने य आदेशः क्रियते परस्वर्णः। कया परिभाषया क्रियते तदपि वदन्ति चेत् सुन्दरम् उत्तरं भविष्यति। का परिभाषा अत्र लग्ना इत्युक्ते स्थानस्य मेलनं करणीयम्। आन्तर्यमेलनं केन क्रियते, कया परिभाषया क्रियते तदपि वदन्तु कृपया। स्थाने प्रसङ्गे
स्थाने सूत्रेण। आम्, बहु सुन्दरतया उत्तरितं शुभा भगिन्या राहं महोदयेन च बहु सुन्दररीत्या अस्य उत्तरं दत्तं। वयं पृष्टवन्तः अतः इत्युक्ते चवर्गे यै परे ञकारादेशः, यतोहि ञकारस्य चवर्गेषु नासिकास्थानीयम् एकम् एव भवति ञकारः, अतः या प्रकृतिः अनुस्वारस्य अस्ति तादृशः एव आदेशः अपेक्षितः भवति। अतः चवर्गे यै परे ञकार रूपेण ञकारः परसवर्णः अनुस्वारस्य स्थाने प्रवर्तते। अग्रिमः प्रश्नः। साम्प्रतम् अंकिता भगिनी प्रश्नं पृच्छेत्। मम सूत्रम् अस्ति जलां जशो अन्ते। प्रश्नः अस्ति केषां वर्णानां स्थाने के के आदेशाः भवन्ति इति कथं ज्ञायते? धन्यवादः अंकिता भगिनी। एतस्य उत्तरम् अस्माकं पूर्व उत्तरे एव निहितम् अस्ति प्रायः। एतस्य उत्तरं कः दातुम् इच्छति? प्रश्नः सम्यक्तया न श्रूयते। प्रश्नः इत्युक्ते अहं वदामि, इत्युक्ते झलां जशो अन्ते इत्यत्र झलां स्थाने जष्कं विधातव्यम्। अतः कस्य झलः स्थाने कः जश् वर्णः प्रयुज्यते इति अस्माभिः कथं ज्ञायते, पुनः कस्य झलः स्थाने कः जश् वर्णः भवति इत्यस्य उल्लेखः अपि करणीयः। अस्तु, कया परिभाषया अत्र आदेशनिश्चयः क्रियते, पुनश्च कस्य स्थाने कः आदेशः इति वक्तव्यम् अस्ति। के वक्तुम् इच्छन्ति? जश अस्माकं गायत्री जी, अन्यः? अस्तु, गायत्री भगिनी भवती वदतु कृपया। महोदय, झलां जसो अन्ते झल प्रत्याहारे पंचम वर्णं मुञ्चयित्वा प्रथम द्वितीय तृतीय चतुर्थ त्रयः श और ह वर्ण आगच्छन्ति। झलां अंतर्गत जस प्रत्याहारे तृतीय अक्षर ज ब ग ळ द वर्ण आगच्छन्ति। अत्र 1 2 3 4 5 जस प्रत्याहारे आगच्छन्ति, अपि तु झलां वर्णे अनेकाः स्थानं तत्र स्थाने अन्तरतमः सूत्र आगच्छन्ति। तेन सहायता वयं कंठस्थान वर्णः क ख ग घ ह आगच्छन्ति। अत्र तुल्यता कः अस्ति? जस् प्रत्याहारे आगच्छन्ति ग, तर्हि यः कंठस्थाने अस्ति तर्हि तुल्यता ग अस्ति। झल प्रत्याहारे अंतर्गते आगच्छन्ति कंठस्थाने, तर्हि अत्र जस् प्रत्याहारे क अस्ति कंठस्थान, तर्हि ग अस्ति। अत्र ग आदेशः भवति। अन्यपि तालुस्थानं च छ झ श आगच्छन्ति, अत्र कः आदेशः? ज आदेशः भवति। पुनः ट ठ मूर्धस्थाने वर्णः का आगच्छन्ति, त ठ ड ढ श आगच्छन्ति, अत्र ड आदेशः भवति। पुनः दन्तस्थाने का वर्ण आगच्छन्ति? त थ द ध श आगच्छन्ति, अत्र द आदेशः भवति। ओष्ठस्थाने प फ ब भ आगच्छन्ति, अत्र ब आदेशः भवति। अत्र स्थाने अन्तरतमः सूत्र सहायता वयं स्थानीय आदेशः कः भवति, स्थानीय मध्ये कः आदेशः भवति, अत्र वयं कुर्मः। बहु सुन्दरं गायत्री भगिनी, बहु विस्तरेण भवत्या एतत् स्पष्टतया ज्ञापितम्। एतस्य उत्तरं पूर्णमस्ति, अतः अग्रिमं प्रश्नं स्वीकुर्मः। अधुना सुमा महोदया प्रश्नं पृच्छेत्। तुल्यस्य प्रयत्नं सवर्णम्। एतस्य सूत्रस्य विवरणसन्दर्भे वयम् अनुस्वारः अनुनासिकः इति पदद्वयं श्रुतवन्तः। अनुस्वार अनुनासिकयोः मध्ये तदा को वा भेदः वर्तते?
बहु सुन्दरं सुमा भगिनी, भवत्याः प्रश्नः बहु उत्तमः विद्यते। अनुस्वार पुनः अनुनासिकयोः कः भेदः विद्यते इति एतासां प्रश्नः विद्यते। अस्य उत्तरम् अस्मत्सु कः दातुम् इच्छति? आम्, शुभा भगिनी भवती वदतु पूर्वं, पुनः हिमांशुजी वदिष्यन्ति। महोदय, अत्र अनुनासिकः स्वतन्त्रवर्णः अस्ति, किन्तु अनुस्वारः स्वरेण सहितेन उच्चार्यमाणः अस्ति। अनुनासिकः मुखनासिकया सहितः वक्तुं शक्यते। मुखनासिका सहितः उच्चार्यमाणः। अस्तु, हिमांशुजी अत्र योजयितुम् इच्छन्ति? प्रश्नः अस्ति अनुस्वारः अनुनासिकः वा? हरि ओम्। आं श्रूयते, हिमांशुजी वदन्तु। यास्य प्रथमं सवर्णम् इत्युक्ते सूत्रे नासिकानुस्वारस्य इत्यत्र नासिकस्तयामागाणान स्थानं नासिका अस्ति। तदनन्तरम् अनुस्वारस्य उपदेशे अजनुनासिक इत्यनेन सूत्रेण यत्र अनुनासिक सन्ति तस्य अनुनासिक भविष्यति। प्रश्नः सम्यक्तया न ज्ञायते। इत्युक्ते अनुस्वार अनुनासिकयोः भेदः वक्तव्यः। आम्, वदन्तु। अनुस्वारः अणुदिसवर्णे अस्ति यवलद्विधा। य इति अनुनासिक और अननुनासिक य व ल य व ल इति अनुनासिक। महेश जी किमपि इत्युक्ते नहीं, एषा तु अस्माकं भगिनी अस्ति, एतासां तु प्रश्नः एव विद्यते। विभाजी भवती वक्तुम् इच्छति वा? अहं वक्तुम् इच्छामि महोदय। अत्र अनुस्वारः नासिका अनुस्वारः इति सूत्रेण नासिकया अनुस्वारस्य उच्चारण नासिकया भवति। अनुनासिकः इत्यत्र मुखोनुनासिकवचनोनुनासिकः मुख नासिका सहित उच्चार्यमाणः वर्णः अनुनासिकः भवति। बहु सुन्दरं विभा भगिनी। एकः भेदः भगिन्या ज्ञापितम्, इत्युक्ते अनुस्वारस्य नासिकया उच्चारणं केवलं, पुनः अनुनासिकस्य मुखेन नासिकया च उच्चारणं। किन्तु अत्र मया एकं योजयितुम् इष्यते। पश्यन्तु, अनुनासिकः इति यद् अस्ति तत्र मुखनासिका वचनो अनुनासिकः इत्यनेन अनुनासिकः शास्त्रीया संज्ञा विद्यते, किन्तु अनुस्वारः काचिदपि शास्त्रीया संज्ञा न विद्यते। अपि तु अस्माभिः एका चर्चा प्रायः पाठ्यक्रमे कृता आसीत्, अयोगवाहानां चर्चा आसीत्। अतः अयोगवाहेषु अनुस्वारस्य अन्तर्भावः भवति इति मया अतिरिक्तम् एकं योजयितुम् इष्यते। यद्यपि वर्णसमाम्नाये अस्य पाठः न भवति, वर्णेषु अस्य गणना नहीं, तथापि प्रयोगकाले एतत् वर्णैः सह युक्तः भूत्वा अस्य प्रयोगः भवति, क्रियते अस्माभिः। अस्तु, उत्तरं स्पष्टं वा सुमा भगिनी? भगिनी, अयोगवाहः अनुस्वारः इति सामान्यतः वदामः खलु? आम्। तदा एतत् कथम् इति इतोपि मम जिज्ञासा पूर्णं न भवति इति चिन्तयामि। किमिति, कः अत्र का जिज्ञासा अवशिष्टा? योगवाहः अयोगवाहः इत्यपि अस्ति खलु? तद् योगवाहः इत्युक्ते अर्थः तत् कथम्?
अयोगवाः नाम चर्चा आसीत् खलु अस्माकं कक्षायां। शेखरजी अपि पृष्टवन्तः, भवत्या अपि पृष्टमासीत्। पुनः मया भाष्यस्य इत्युक्ते पङ्क्तिः दर्शिता आसीत्, तत्र अयोगवाहेषु केषां केषां गणना अस्ति। अयोगवाहः इत्युक्ते अयुक्ताः योगं वहन्ति, निर्दिष्टाः न सन्ति क्वचिदपि, तथापि योगं निर्वहन्ति इत्युक्ते प्रयोगकाले तेषाम् उपयोगः दृश्यते। सामान्येन ते अयोगवाः। यथा पश्यन्तु, अनुनासिकस्य यथा अचां भेदेषु अनुनासिकभेदः एकः विद्यते, तथा अनुस्वारः कस्यापि भेदः उल्लिखितः वा क्वचिदपि नोल्लिखितः, किन्तु केवलं नासिका अनुस्वारस्य इत्यत्र स्थाननिर्णयः अस्ति अस्य। किन्तु अनुस्वारस्य स्वतन्त्रतया प्रयोगः दृश्यते वा? अनुस्वारस्य ययि परसवर्णः इति सूत्रस्य चर्चा क्रियमाणा अस्ति। तत्रापि वयं पश्यामः अनुस्वारस्य स्थाने परसवर्णः भवति, किन्तु किम् अनुस्वारः स्वतन्त्रतया तिष्ठति वा तत्र, अथवा वर्णाश्रितः भूत्वा एव तिष्ठति? किन्तु पश्यन्तु, अनुनासिकसंज्ञा अ इति अनुनासिकः भवति, अ इत्यस्यैव योगः सर्वत्र भवति, अतः स्वतन्त्रानुनासिकः अ इति भवत्येव। तथैव इ इति स्वतन्त्रानुनासिकवर्णः। अस्तु, एवं प्रकारेण अन्येषाम् अचाम् अस्माभिः भेदः द्रष्टुं शक्यः। इदानीं स्पष्टं खलु? अग्रिमः प्रश्नः स्वागतम्। इदानीम् अलका भगिनीं निवेदयामि, ते प्रश्नं पृच्छेत्। मम चतुर्थः प्रश्नः अस्ति, षष्ठोटि इति सूत्रेण सह सम्बन्धितं वार्तिकं किम्? धन्यवादः अलका भगिनी। एतेषां प्रश्नः अस्ति षष्ठोटि इति सूत्रसम्बन्धितं वार्तिकं किम् इत्युक्ते, अत्र अस्माभिः एकं वार्तिकं चर्चितम् आसीत्, तस्य उल्लेखः करणीयः। तत् किं वार्तिकम्? यतोहि षष्ठोटि इत्यस्य विषये एव तस्यापि प्रवृत्तिः भवति। अस्य उत्तरम् अस्मत्सु के दातुम् इच्छन्ति? अहं महोदय। अब्राहम रिंकू भगिनी भवती वदतु। षष्ठोटि इत्यत्र छत्वममिति वाच्यमिति वार्तिकम् आयाति। इति वार्तिकस्य अर्थं भवति झयः परस्य सस्य छत्वमिति वाच्यम् अमि परे इति। बहु सुन्दरं भगिनी। एतस्य सूत्रस्य क्रमे अस्माभिः एकं वार्तिकं दृष्टमासीत्, छत्वम् अमि इति वाच्यम्। इत्युक्ते षष्ठोटि इति अटि यत् उक्तम्, अमि परे अपि तत् कार्यं वक्तव्यम् इति अस्य सामान्यार्थः भवति। अस्तु, अग्रिमः प्रश्नः। इदानीं मोहन महोदयः प्रश्नं पृच्छेत्। मम प्रश्नमस्ति, कतिपयानि उदाहरणानि सन्ति। पुरुषः करोति, अर्धविसर्गयुक्तं पुरुषः करोति, पुरुषः खनति, अर्धविसर्गयुक्तं पुरुषः खनति। एतेषु उदाहरणेषु विसर्जनीयस्य सह एतेन सूत्रेण सकारादेशः किमर्थं न जातः? धन्यवादः मोहन महोदय। एतेषां प्रश्नः भवति पुरुषः करोति इत्यत्र यदा विसर्गः भवति तदा पुरुषः करोति इत्येवं रूपं भवति। पुनः पुरुषः खनति इत्येवं यदा खनति क ख परे अर्धविसर्गादेशः केन सूत्रेण भवति इति वक्तव्यम् अस्ति। वदन्ति वा? अस्तु, हिमांशु जी भवान् वदतु क्षन्तव्याम्। इत्यनेन सूत्रेण कवर्गे पवर्गे च विसर्गस्य कपौस्तः चाद् विसर्गः अर्धविसर्गः। सुन्दरम्। अत्र किमपि योजयितुम् इच्छन्ति ब्राह्म महोदय? जी वदन्तु कृपया। कपौ च इत्यनेन सूत्रेण कवर्गे पवर्गे च परे विसर्गः कवर्गे परे उपपदमानीय जीवमूल्यः पवर्गे परे उपपदमान्यादेशः क्रियते। अन्यत् किमपि? भवतः उत्तरं पूर्णं वा?
पूर्णम्। अस्तु, तर्हि कुप्पोः कपौ च इति सूत्रेण अत्र वयं दृष्टवन्तः ककारे परे जिह्वामूलीयादेशः इत्युक्ते विसर्गानन्तरं यदा ककारः अस्ति चेत् जिह्वामूलीयादेशः, पुनः पकारः अस्ति चेत् विसर्जनीय आदेशः। पुनः कुप्पोः कपौ च इति अत्र चकारग्रहणं विद्यते। चकारेण अत्र विसर्गस्यापि समावेशः भवति, इत्युक्ते विसर्गस्य विसर्गादेशोऽपि भवति। अतः पुरुषः करोति इत्यपि रूपं दृश्यते, पुरुषः करोति इत्यपि रूपं दृश्यते इत्येव योजनीयमासीत् मया। अन्यः प्रश्नः अन्ये किम् अस्ति? समयः जायमानः विद्यते। यदि पञ्चमचक्रः करणीयः चेत् भवताम् इच्छा, नो चेत् अत्रैव विरमामः। करणीयः चेत् अग्रिमः प्रश्नः वक्तव्यः। पञ्चमचक्रस्य प्रथमं प्रश्नमस्ति अर्चना भगिनीं कृते। प्रश्नं पृच्छेत्। मम पञ्चमे चक्रे पञ्चमः प्रश्नः वर्तते अनुस्वारस्य यै परसवर्णः मम सूत्रः आसीत्। अत्र इत्यनेन सूत्रेण इतस्य सूत्रस्य उदाहरणानि के भवन्ति उदाहरणानि? धन्यवादः अर्चना भगिनी। एताः अनुस्वारस्य यै परसवर्णः इत्यस्य उदाहरणं किम् इत्युक्ते कानि उदाहरणानि सन्ति इति के वक्तुम् इच्छन्ति? उदाहरणम् अस्य किम्? अनुस्वारस्य यै परसवर्णः इत्यस्य उदाहरणं किम्? स्मरामः वा वयम्? आम्, हिमांशु जी भवान् वदतु। अहं वदामि महोदय। आम्, गायत्री जी भवती वदतु, बहु कालात् नोक्तवती। वदतु। गायत्री भगिनी क्षणं तिष्ठतु। विभा भगिनी वदेत्। अल्पं वदति एषा। वदन्तु विभा जी। आम् महोदय। अत्र शान्तः, अंकितः, अंचितः, गुञ्जति, कान्तः एते उदाहरणानि सन्ति महोदय। आम्, बहु सुन्दरं, बहूनि उदाहरणानि दर्शितानि। धन्यवादः। आम्, स्वागतं। शान्तः इति उदाहरणम् अस्माकं ग्रन्थे आसीत्। पुनः अंकितः, अंचितः, अत्र सर्वत्रापि अनुस्वारस्य यै परे परसवर्णादेशः भवति इति अस्माभिः दृश्यते। अस्तु, ब्राह्म जी किमपि योजयितुम् इच्छन्ति वा? इच्छन्ति। वदन्तु। दान्तः, गुम्फितः, गुम्फे, गन्ता, गन्ता, कान्ता इत्यनेन। बहु सुन्दरम्। एवं प्रकारेण अस्माभिः अस्य बहूनि उदाहरणानि द्रष्टुं शक्यानि। अन्यः प्रश्नः? इदानीम् अंकिता भगिन्याः कृते अवसरः। अस्तु, प्रश्नः अस्ति जलां जशो अन्ते इत्यस्य सूत्रस्य अर्थः किम्? जलां जशो अन्ते इत्यस्य सामान्यार्थः अपेक्षितः। प्रायः पदार्थविचारे अस्माभिः एतस्य चर्चा कृता अपि। एतस्य उत्तरं भवत्सु कश्चन वदति चेत् हर्षः। के वक्तुम् इच्छन्ति? आम्, शुभा भगिनी भवती वदतु कृपया। अत्र जलां स्थाने जश् आदेशः भवति और पदान्ते विद्यमानानां जलः स्थाने जशः आदेशः भवति। बहु सुन्दरम्। अस्माभिः दृष्टम् आसीत् अत्र पदस्य इत्यस्य अधिकारः भवति, अतः पदान्तस्य झलः स्थाने आदेशः भवति। जशः इत्युक्ते जशः आदेशरूपेण प्रयुज्यते। जशः इति बहुवचनान्तं रूपम् अत्र भवति, इत्युक्ते प्रथमा बहुवचनस्य रूपं भवति, अतः जशाः आदेशाः स्युः इत्येवं बहुवचने प्रयोगः आसीत्। अस्तु, अग्रिमः प्रश्नः। इदानीं सुमा भगिनीं प्रश्नं पृच्छेत्। स्वराः ह्रस्वः, दीर्घः, प्लुतः इति सन्ति खलु। तत्र प्लुत शब्दस्य कोऽर्थः?
तथा तस्य प्रायोगिकता अस्माकं मातृभाषायाः व्याकरणे किमर्थं न दृश्यते? बहु सुन्दरः प्रश्नः अस्ति, समाजाय कृते उपयोगी प्रश्नः अस्ति। इत्युक्ते प्लुतः, प्लुत शब्दस्य कः अर्थः इत्युक्ते यदि संज्ञाविशेषः अस्ति चेत् तद् वक्तव्यम्। इत्युक्ते प्लुतपदेन कस्य ग्रहणं भवति इति वक्तव्यं। पुनः अस्माकं मातृभाषायाम् इत्युक्ते वयं यां कामपि भाषां वदामः तस्यां भाषायां प्लुतवर्णस्य प्रयोगः दृश्यते चेत् तदपि वक्तव्यं। यदि प्लुतः प्रयोगः न दृश्यते चेत् किमर्थं न भवति इत्यस्य हेतुः दातव्यः। अस्य उत्तरम् अस्मत् शुकः प्रयतितुम् इच्छन्ति? राहम जी, अन्यः हिमांशु जी, अन्ये के? शुभा भगिनी, अन्यः? अहमपि महोदय। गायत्री जी, इत्युक्ते वयं सर्वेपि उक्तवन्तः स्मः पूर्वम्, अतः चिन्ता नास्ति। शुभश्री भगिनी, शुभश्री भगिनी भवती वदतु। सुश्री प्रियंवदाजी, सुश्री प्रियंवदाजी वदन्ति वा? वदन्तु कृपया। प्लुत इत्यर्थः स्त्रीमात्रिक वर्ण उच्यते। वयं यदा संबोधनं क्रियते तदा प्लुत इत्यत्र प्रयोगः भवति। संबोधने भवति खलु भवत्याः मातृभाषायाम्, इत्युक्ते भवती उत्कलप्रदेशात् अस्ति खलु, भवत्याः मातृभाषायाम् अस्य प्रयोगः दृश्यते क्वचिदपि? सर्वथा न, परञ्च कुत्रापि। पश्यन्तु प्रियंवदाजी, एकं प्रश्नं पृच्छामि। भवती यदि दूरात् कमपि आह्वातुम् इच्छति, इत्युक्ते भवत्याः दूरम् अस्ति, भवती आह्वातुम् इच्छति चेत् किं वदति? स्वीयां मातृभाषायां वदति वा कृपया? किमुच्यते? इत्युक्ते पितुः आह्वानं करणीयं दूरात् चेत् उत्कलप्रदेशे किम् उच्यते? संकोचः मास्तु, कृपया वदन्तु। यतोहि एतत् किमस्ति, समाजस्य लाभाय अस्ति खलु अयं प्रश्नः। वयं न जानीमः प्रयुञ्जमहे, किन्तु वदन्तु कृपया। विश्वनाथ जी, भवान् स्पष्टं वदति वा? भवतः प्रदेशे किम् उच्यते पितुः आह्वानाय दूरात्? हे बापा, अंतिम हे प्रथम पद हे इति दीर्घं करणीयं। हे बापा, हे भाई, हे सान भाई, अत्र कनिष्ठ भ्राता, हे सान भाई, हे सान भौणी। धन्यवादः। शुमा भगिनी, भवत्याः मातृभाषा का? मम तु कन्नड। तत्र इत्युक्ते वयं कमपि बालकम् आह्वातुम् इच्छामः यदा दूरात्, तदा किम् उच्यते? किमिति भगिनि? कमपि बालकं दूरात् आह्वातुम् इच्छामः, पुत्र अत्र आगच्छतु एवं वक्तुम् इच्छामः, तर्हि संबोधने पश्यन्तु। प्रयत्नः अस्ति वा? शुभा भगिनी, भवती वदतु किमपि। एतत् कृतः सूक्ष्मबाह्य प्रयत्नः अस्ति वा? अतः लौकिकव्यवहारस्य ज्ञानं भवति एव, बट् पश्यन्तु, इदानीं मया प्रायोगिका दर्शिता खलु, यथा विश्वनाथ जी उक्तवन्तः। हे पप्पा, आं महोदय। पुनः यथा स्मा भगिनी उक्तवती, तथापि त्रिमात्रिकस्य उच्चारणं वयं न जानीमः केवलं, यतोहि लेखनं न कुर्मः तस्य, किन्तु अस्माकं प्रयोगः क्रियते। अतः लोकभाषायामपि प्लुतवर्णः विद्यते, यस्य प्रयोगः अस्माभिः क्रियते। पुनः प्लुत एका शास्त्रीयसंज्ञा अस्ति। इत्युक्ते ऊ इति त्रिमात्रिक उकारस्य उच्चारणकालसदृशं, यस्य उच्चारणकालः, यस्य वर्णस्य उच्चारणकालः, तस्य सामान्येन प्लुत इति संज्ञा क्रियते। एषा शास्त्रीया संज्ञा विद्यते। अस्तु, इदानीम् एतस्य उत्तरं पूर्णं मन्ये। अग्रिमं प्रश्नं स्वीकुर्मः।
कृपया अलकाजी प्रश्नं पृच्छेत्। मम पञ्चमप्रश्नः अस्ति षष्ठोटी इति सूत्रस्य तत् शिवः इत्यस्मिन् उदाहरणे पूर्वत्रा सिद्धम् इति सूत्रस्य उपस्थितिः कथं भवति? धन्यवादः अलका भगिनी। एतासां प्रश्नः अस्ति तत् शिवः इत्युक्ते तत् शिवः इति उदाहरणम् अस्माभिः दृष्टमासीत् अस्य सूत्रस्य। पुनः अत्र इत्युक्ते शास्त्राणां प्रवृत्तिः भवति, पुनः पूर्वत्रा सिद्धम् इति शास्त्रम् उपतिष्ठते, तेन आदेशनिश्चयः क्रियते। अतः केषां केषां शास्त्राणाम् उपस्थितिः पुनः पूर्वत्रा सिद्धम् इत्यस्य प्रसक्तिः कथं भवति, कस्य असिद्धत्वं विधीयते, कस्य च प्रवृत्त्या आदेशः विधीयते इत्येवम् अस्माभिः सङ्घटनं करणीयम्। अस्य उत्तरम् अस्मत्शुके के दातुम् इच्छन्ति? आम्, रिङ्कु भगिनी भवती वक्तुम् इच्छति? आं महोदया, वदतु कृपया। तद् शिवः इत्यत्र सूत्रत्रयम् आगच्छति, षष्ठो अटि इतोपि खरि च स्तोः श्चुनाश्चुः इति। अत्र षष्ठो अटि इत्यस्य सूत्रसङ्ख्या अस्ति अष्टमध्यायस्य चतुर्थपादस्य 63 तमा। खरि च इत्यत्र सूत्रसङ्ख्या अस्ति अष्टमोध्यायस्य चतुर्थपादस्य 55। अतः द्वयमेव, एक परत्रिपादी अस्ति, पूर्वत्रिपादी अस्ति। अत्र पूर्वत्रिपादीशास्त्रं प्रति परस्त्रिपादीशास्त्रम् असिद्धं भवति। अतः पूर्वत्रिपादीशास्त्रम् अतः खरि च इति इत्यस्य प्रवृत्तिः भवति। तदनन्तरं यदि स्तोः श्चुनाश्चु इति सूत्रम् आयाति, इत्यस्य सूत्रसङ्ख्या वर्तते अष्टमध्यायस्य चतुर्थपादस्य 44 तमः। अतः खरि च इत्यस्य दृष्टेः इति पूर्वत्रिपादी अस्ति। तर्हि पूर्वत्रिपादी इति खरि च वर्तते। अतः खरि च इति असिद्ध्यं भवति स्तोः श्चुनाश्चु इत्यस्य दृष्टेः। तर्हि प्रागेव स्तोः श्चुनाश्चुः इत्यस्य प्राप्तिः भवति, तदनन्तरं खरि च इत्यस्य प्राप्तिः भवति, अन्तिमे षष्ठो अटि इत्यस्य प्राप्तिः भवति। इत्येवं पूर्वत्रा सिद्धम् इत्यनेन निश्चयते। उत्तरं पूर्णं भगिनी? आं महोदया। बहु सुन्दरम् उत्तरितं, बहु स्पष्टम् उत्तरितं, सूत्रसङ्ख्यायाः उल्लेखपुरस्सरम् उत्तरितम्, अतः धन्यवादार्हा भवति। अत्र वयं दृष्टवन्तः सूत्रत्रयस्य एकत्रैव प्राप्तिः। तद् शिवः इति वदामः चेत् त्रयाणां सूत्राणाम् अत्र प्राप्तिः विद्यते, स्तोश्चुनाश्चु पुनः खरि च षष्ठोति। अत्र कस्य प्रवृत्तिः भवेत् इत्यस्य निश्चयाय पूर्वत्रा सिद्धम् आगच्छति। अतः षष्ठोटि इत्यस्य इत्युक्ते स्तोश्चुनाश्चु इति सूत्रदृष्ट्या खरि च षष्ठोटि इत्यनयोः असिद्धत्वं, तर्हि पूर्वं तस्य प्रवृत्तिः, पुनः खरि च पुनश्च षष्ठोटि इत्यस्य विषयतायां सत्यां खरि च इत्यस्य प्रवृत्तिः षष्ठोटि इत्यस्य सिद्धत्वं पूर्वत्रा सिद्धम् इत्यनेन विधीयते। अन्ते च षष्ठोटि इत्यस्य प्रवृत्त्या पूर्वं दकारस्य जकारादेशः, पुनः जकारस्य चर्त्वे कृते चकारादेशः, पुनः षष्ठोटि इत्यनेन छकारे कृते तच्च शिवः अपि भवति, तच्छिवः अपि भवति। इत्येवं रूपम् अस्माभिः दृश्यते। अस्तु, अग्रिमः प्रश्नः, अन्तिमः प्रश्नः विद्यते मन्ये। पञ्चमचक्रस्य अन्तिमः प्रश्नः मोहनो महोदय प्रश्नं पृच्छेत्। पञ्चमं प्रश्नमस्ति, यदि विसर्जनीयस्य अनन्तरम् अखर् अर्थात् खर् भिन्नाः हल् वर्णाः सन्ति तर्हि किं भविष्यति? बहु सुन्दरः प्रश्नः मोहन जी। एतेषां प्रश्नः अस्ति, अस्माभिः खरि परे विसर्जनीयस्य सकारादेशः क्रियते, किन्तु खर् अतिरिक्तम् अपि हल् वर्णः विद्यते। तस्मिन् परे किमपि विधानम् अस्ति वा इत्युक्ते विसर्गस्य कः आदेशः भवति, अथवा विसर्गात् पूर्वं या अवस्था भवति रु इति अवस्था, तस्याम् अवस्थायां वा आदेशः कृत्वा आदेशे कृते सति विसर्गे कः परिवर्तनः इति एतेषाम् आशयः अस्ति। एतस्य उत्तरम् अस्मत्शुकः कः दातुम् इच्छति? ब्राह्म महोदयः। अन्यः?
अस्तु, ब्राह्म महोदय भवान् वदतु। जी, विसर्गः परे खरि अनन्तरं यदि हल वर्ण वर्तते, यस्य यदा हर्ष वर्ण वर्तते पदमे, तर् हर्षिच इत्यनेन सूत्रेण विसर्गस्य स्थाने रुत्व कृते और अतो प्लुतार् रूपे अथवा हर्षिच इत्यनेन यकारे कृते इति रूपं वर्तते। नहीं था। आम्, पूर्णं वा? पूर्णम्। अन्ये केचन किमपि योजयितुम् इच्छन्ति वा अत्र? अस्तु, एवं प्रकारेण एतद् ब्राह्म महोदयेन हसिच इत्यस्य उल्लेखः कृतः। इत्युक्ते हस् प्रत्याहारस्थः यदि वर्णः भवति, हस् प्रत्याहारः च हल वर्णेषु आगच्छति किन्तु खर प्रत्याहारे नास्ति, अतः तस्मिन् परे रु इत्यस्य उकारादेशे कृते सति पुनः ओकारादेशे कृते पुनः इत्युक्ते पूर्वसवर्णादिकं कृत्वा तथा रूपं भवति, अतः विसर्गस्य स्थाने ओकारस्य श्रवणं भवति। पुनः यदि इत्युक्ते भो भगो अगो अपूर्वस्य योषि इत्यपि विद्यते, अत्रापि अच विहाय अच वर्णान् विहाय यदा अशि इत्युक्ते ये वर्णाः अवशिष्टाः अच पुनः हय वरटतः श पर्यन्तम्, यदि हस् एव अस्ति, एवं प्रकारेण हस् एव तत्रापि विद्यते, किन्तु अवर्णपूर्वकं यदि अस्ति, अवर्णानन्तरं रु अस्ति पुनः हस् अस्ति चेत् अत्रापि वयं पश्यामः यकारादेशोऽपि भवति भो भगो अघो अपूर्वस्य योषि, पुनः हलि सर्वेषाम् इत्यनेन तस्य लोपविधानमपि विद्यते, पुनः लोपः शाकल्यस्य इत्यनेनापि यकारस्य वैकल्पिक लोपविधानं विद्यते एव। पुनश्च एकम् इतोपि सूत्रम् अस्ति यत्र रोरि इत्यस्य प्रवृत्तिः, इत्युक्ते रकारः यदि परे अस्ति, हस् प्रत्याहारेषु अपि यदि रु अनन्तरं रकारः अस्ति चेत् रोरि इत्यस्य विषयता भवति। ततः परं यदि अण् इत्युक्ते अण् प्रत्याहारस्थः वर्णः अस्ति अ इ उ इति, पूर्वणकारेण अण् प्रत्याहारः गृह्यते ढ्रलोपे पूर्वस्य दीर्घोणः इत्यत्र। यदि अण् प्रत्याहारस्थः कश्चन वर्णः अस्ति, पुनः इत्युक्ते रेफ लोप निमित्तं यदि रेफः परे अस्ति चेत् तस्य अणः अस्माभिः दीर्घः अपि दृष्टः वर्तते। एवं प्रकारेण प्रयोगेषु वैचित्र्यं, यद्यपि विसर्गे साक्षात् आदेशः नहीं, किन्तु विसर्गस्य स्वरूपे परिवर्तनम् अस्माभिः तथा दृश्यते, पुनः प्रयोगे परिवर्तनं दृश्यते यदि तथा अस्ति चेत्। अस्तु, एवं प्रकारेण अस्य विशद उत्तरम् अस्ति। एतस्य यावत् सङ्कलनम् इच्छामः तावत् कर्तुं शक्नुमः, किन्तु सामान्येन यदस्माभिः पठितं तत्र एषः अंशः आगच्छति। अस्तु, सन्तुष्टा वा मोहनजी? धन्यवादः। किं मोहनजी किमपि योजयितुम् इष्यते भवता? धन्यवादः, अहं सन्तुष्टः अस्मि। स्वागतं स्वागतम्। अस्तु, सर्वेभ्यो धन्यवादः। मत्पक्षतः उत्तराणि पूर्णानि। अग्रे विश्वनाथजी गदाधरजी सञ्चालनं कुर्वन्तु एतस्य। धन्यवादः। वयं जानीमः एव मासद्वयात् वयं सर्वे अपि लघुसिद्धान्तकौमुदीवर्गे पठन्तः स्मः, अतः अस्माकं सर्वेषां प्राप्तज्ञानस्य दृढतार्थं स्पष्टार्थं च आचार्याभिः एतादृशः प्रश्नकालः समायोजितः। अतः न केवलं समायोजितः अपि च स्व अमूल्यं समयम् अपि प्रदत्तवत्यः। अतः ताभ्यः अहम् अस्माकं सर्वेषां पक्षतः कृतज्ञताः विज्ञापयामि। अपि च ये प्रश्नकर्तारः सन्ति ते अपि महता उत्साहेन भागं स्वीकृतवन्तः, प्रश्नान् च पृष्टवन्तः। अतः तेभ्यः सर्वेभ्यः अहं कृतज्ञताः समर्पयामि। अपि च ये द्रष्टारः सन्ति, श्रोतारः सन्ति, सर्वे अपि प्रतिभागिनः, सर्वे अपि यतोहि सज्जतायै समयः न प्रदत्तः आसीत्, तथापि सर्वे महता उत्साहेन
उत्तराणि प्रदत्तवन्तः, प्रयासं च कृतवन्तः। अतः सर्वाभ्यश्च अहं मत्पक्षतः, संस्कृतभारतीपक्षतः, सर्वेषां पक्षतः अहं धन्यवादाः समर्पयामि। इतोपि अग्रे अपि एतादृशः कार्यक्रमः भवतु इति अस्माकं सर्वेषाम् आशा वर्तते, येन अस्माकं प्राप्तज्ञानस्य इतोपि स्पष्टता दृढता च भविष्यति इति कामये। अनन्तरं शान्तिमन्त्रेण अस्य कार्यक्रमस्य सूचना एका विद्यते। श्वः अजन्तपुल्लिङ्गप्रकरणस्य इत्युक्ते उद्घाटनसत्रम् अस्ति 10 वादनात् 11 पर्यन्तम्। अतः वयं तत्र युक्ताः भवामः। तत्र इत्युक्ते कार्यक्रमस्य रूपरेखा निर्मिता अस्ति, तदपि संवादे प्रेषयिष्यते। अस्माकं यद् दायित्वं तस्य निर्वाहं वयं करिष्यामः सम्यक्तया। पुनः अस्माकं प्रयासः बहु उत्तमः आसीत्, एतदर्थं वयं धन्यवादार्हाः। इदानीं शान्तिपाठेन अस्याः सभायाः विरामः क्रियते। शान्तिपाठाय विश्वनाथजी निवेदयामि। ॐ द्यौः शान्ति अन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः।